अस्मद्गुरुभ्यो नमः। अस्मत्परमगुरुभ्यो नमः। अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। श्रीरङ्गनाथदिव्यमणिपादकाभ्यां नमः। ರತ್ನಸಾಮಾನ್ಯ ಪದ್ಧತಿ 481 ರಿಂದ 500 ತನಕ ಜೊತೆಗೆ ಹೇಳುವಂತದ್ದು. ಆಮೇಲೆ ಮುಂದುವರಿಸೋದು. ಅಥ ಪಂಚದಶ ರತ್ನಸಾಮಾನ್ಯ ಪದ್ಧತಿ. ಉದರ್ಚಿಷಸ್ತೆ ರಂಗೇಂದ್ರ ಪಾದಾವನಿ ಬಹಿರ್ಮಣೀನ್ ಅಂತರ್ಮಣಿರವಂ ಸತ್ವಾ ಮನ್ಯೇ ರೋಮಾಂಚಿತಾಕೃತೀನ್ ವಿದೇಹಿ ಶೌರೇರ್ಮಣಿಪಾದುಕೆ ತ್ವಂ विपद्यमाने मयि रश्मिजालैः आसीदतामन्तककिङ्कराणां वित्रासनान् वेत्रलताविशेषान् मुकुन्दपादावनिमध्यनाड्या मूर्धन्यया निष्पततो मुमुक्षोः आब्रह्मलोकादवलम्बनार्थम् रत्नानि ते रश्मिगणं सृजन्ति असूर्यभेद्यां रजनीं प्रजानाम् आलोकमात्रेण निवारयन्ति अमोघवृत्तिर्मणिपादरक्षे मुरद्विषो मूर्तिमती दया त्वम् रङ्गेशपादावनितावकानाम् रत्नोपलानां द्युतयः स्फुरन्ति चयःफलानां श्रुतिवल्लरीणाम् उपघ्नशाखा इव निर्व्यपायाः तस्यापि पुंसः कनकापगायाः पुण्ये सलीलं पुलिनेशयालोः समीपवृत्तिर्मणिपादुके त्वम् संवाहयन्तीव पदं करैः स्वैः दिदृक्ष्यमाणस्य परं निधानं स्नेहान्विते योगदशाविशेषे संवित्रदीप्तं मणिपादरक्षे सन्धुक्षयन्तीव मरीचयस्ते समाधिभाजां तनुते त्वदीयाम् रङ्गेशपादावनिरत्नपङ्क्तिः स्थानं प्रयातुं तमसः परं तत् प्रदीपकृत्यं प्रभया महत्या बध्नासि रङ्गेश्वरपादरक्षे मन्ये यथार्हं मणिरश्मिजालैः सेवानतानां त्रिदशेश्वराणाम् शेषापटीं शेखरसन्निकृष्टाम् भजन्ति रङ्गेश्वरपादरक्षे प्रकल्पयन्तो विविधान् पुमर्थान् उदत्किशश्चिन्तयतां जनानां चिन्तामणित्वं मणयस्त्वदीयाः नाथस्य दत्ते नदराजकन्या पातुं शुभान् पादनखेन्दुरश्मीन् मणिप्रभाभिः प्रतिपन्नपक्षाम् लीलाचकोरीमिव पादुके त्वाम् जनस्य रङ्गेश्वरपादुके त्वम् जातानुकम्पा जनयस्य यत्नात् आकृष्य दूरान् मणिरश्मिजालैः अनन्यलक्ष्याणि विलोचनानि रङ्गेशपादावनितावकीनैः स्पृष्टाः कदाचिन्मणिरश्मिपाशैः कालस्य घोरं न भजन्ति भूयः
कारागृहान्तेषु कशाभिघातम् रत्नानि रङ्गेश्वरपादरक्षे त्वदाश्रितान्यप्रतिघैर्मयूखैः आसेदुषीणां श्रुतिसुन्दरीणां वितन्मते वर्णनिचोदलक्ष्मी निद्रारसप्रणयिनो मणिपादरक्षे रङ्गेश्वरस्य सविधं प्रतिपद्यमाना शय्या फणीन्द्रमभितो भवती विधत्ते रत्नांशुभिर्यवनिकामिव दर्शनीयाम् सद्यस्त्वदुद्ग्रहदशानमिताकृतीनां स्रस्तां शुकं निजरुचा मणिपादुके त्वम् पद्मासहाय परिवारविलासिनीनां पट्टांशुकैरिव पयोधरमावृणोषि देवस्य रङ्गवसतेः पुरतः प्रवृत्तैः उद्धूतविश्वतिमिरां मणिरश्मिजालैः मन्ये मदीयहृदयायतनप्रवेश मङ्गलदीपकणिकां मणिपादुके त्वाम् आकीर्णरत्ननिकरां मणिपादुके त्वाम् रङ्गेश्वरस्य ललितां विपणिं प्रतीमाम् यत्संश्रयेण भवति स्थिरभक्तिमूल्यम् कैवल्यमत्र जगतां क्रयविक्रयार्थम् व्यङ्क्तुं क्षमं भगवतो जगदीश्वरत्वम् वज्राङ्कुशध्वजसरोरुहचक्रचिह्नम् आश्लिष्य निर्भररुचिं मणिपादुके त्वाम् आसीदनाभरणसुन्दरमङ्घ्रिपद्मम् रत्नप्रभापटलचक्रमनोहरात्मम् पद्मारुणं पदमिदं त्वयि रङ्गभर्तुः मन्ये तदेतदुभयं मणिपादरक्षे चक्राब्जमण्डलमकिञ्चन रक्षणार्थम् ಸ್ವಯಂ ಪ್ರಣಮತಾಂ 500 ಶ್ಲೋಕಗಳು ಆಯ್ತು. ಇಲ್ಲಿಂದ ಮುಂದಕ್ಕೆ 2 ಲೈನ್ ಅನ್ನ ಸೇರಿಸಿ ಒಂದು ಸೆಂಟೆನ್ಸ್ ಹೇಳ್ತೀನಿ, ಅದನ್ನ ನೀವು ರಿಪೀಟ್ ಮಾಡಬೇಕು. 501ರಿಂದ 520 ಆಮೇಲೆ ಹೊಸ ಪಾಠ ಮುಂದಕ್ಕೆ 530 ತನಕ. 530. ನಿನ್ನೆ 30 ಹೇಳ್ತಲ್ಲ, ಕರೆಕ್ಟ್. प्रासात् स्वयं प्रणमतां तनुजेश्वराणां सङ्ख्येवलो न शिरसामपि मौलिरत्नैः त्रासात् स्वयं प्रणमतां धनुजेश्वराणां सङ्ख्येवलो न शिरसामपि मौलिरत्नैः त्रासात् स्वयं प्रणमतां धनुजेश्वराणां सङ्ख्येवलून शिरसामपि मौलिरत्नैः आयोज्ययत्यनुकलं मणिपादुके त्वां सैरन्ध्रिकेव मुरवैरिकृपाणधाराम् आयोजयत्यनुकलं मणिपादुके त्वां तैरन्ध्रिकेव मुरवैरिकृपाणधारा आयोजयत्यनुकलं मणिपादुके त्वां सैरन्ध्रिकेव मुरवैरिकृपाणधारा आस्कन्दनानि विबुधेन्द्रशिखामणीनां त्वामाश्रितान्यसुरसूदनपादरक्षे आस्कन्धनानि विबुधेन्द्रशिखामणीनां त्वामाश्रितान्यसुरसूदनपादरक्षे आस्कन्दनानि विबुधेन्द्रशिखामणीनां त्वामाश्रितान्यसुरसूदनपादरक्षे रत्नानि ते स्तुतिसुवर्णपरीक्षणार्थे नूनं भजन्ति निकषोपलतां कवीनाम्
रत्नानि ते स्तुतिसुवर्णपरीक्षणार्थे नूनं भजन्ति निकषोपलतां कवीनाम् रत्नानि ते स्तुति सुवर्ण परीक्षणार्थे नूनं भजन्ति निकषोपलतां कवीनाम् पादावनि प्रणयिनां प्रतिपादितार्थां क्रीडा सरोजमिव शौरिपदं वहन्तीम् पादावनि प्रणयिनां प्रतिपादितार्थाम् क्रीडा सरोजमिव शौरिपदं वहन्तीम् पादावनि प्रणयिनां प्रतिपादितार्थां क्रीडा सरोजमिव शौरिपदं वहन्तीम् अत्युक्तरत्ननिकरप्रतिपन्नशोभाम् पश्यामि रोहणगिरेरधिदेवतां त्वाम् प्रत्युक्तरत्ननिकरप्रतिपन्नशोभाम् पश्यामि रोहणगिरेरधिदेवतां त्वाम् प्रत्युक्तरत्ननिकर प्रतिपन्नशोभाम् पश्यामि रोहणगिरेरधिदेवतां त्वाम् यामेव रत्नकिरणैर्मणिपादरक्षे चूडापदे तनुभृतां भवति विधत्ते यामेव रत्नकिरणैः स्मनिपादरक्ष्ये चूडापदे तनुभृतां भवति विधत्ते यामेव रत्नकिरणैर्मणिपादरक्षे चूडापदे तनुभृतां भवती विधत्ते शक्रादिदैवतशिखामणिरज्यमानैः तामेव ते प्रकटयन्ति पदैरभिज्ञाम् शक्रादिदैवतशिखामणिरज्यमानैः तामेव ते प्रकटयन्ति पदैरभिज्ञाम् शक्रादिदैवतशिखामणिरज्यमानैः तामेव ते प्रकटयन्ति पदैरभिख्याम् रत्नाङ्कुरैरविरला मणिपादरक्षे पाकोन्मुखैः परिगता पुरुषार्थसस्यैः रत्नाकुरैरविरला मणिपादरक्ष्ये पाकोन्मुखैः परिगता पुरुषार्थसस्यैः रत्नाङ्कुरैरविरला मणिपादरक्षे पाकोन्मुखैः परिगता पुरुषार्थसस्यैः देवेन रङ्गपतिना जगतां विभूत्यै केदारिकेव कृपया परिकल्पिता त्वम् देवेन रङ्गपतिना जगतां विभूत्यै केदारिकेव कृपया परिकल्पिता त्वम् देवेन रङ्गपतिना जगतां विभूत्यै केदारिकेव कृपया परिकल्पिता त्वम् निर्धूतमोहतिमिरास्तव रत्नदीपैः निर्विश्यमानविभवं नदराजपुत्र्या निर्धूतमोहतिमिरास्तव रत्नदीपैः निर्विश्यमानविभवं नदराजपुत्र्या निर्धूतमोहतिमिरास्तव रत्नदीपैः निर्विश्यमानविभवं नदराजपुत्र्या प्रत्यक्षयन्ति निगमान्तनिगूढमर्थम् पादावनि त्वयि निवेशितभावबन्धाः प्रत्यक्षयन्ति निगमान्तनिगूढमर्थम् पादावनि त्वयि निवेशितभावबन्धाः प्रत्यक्षयन्ति निगमान्तनिगूढमर्थम् पादावनि त्वयि निवेशितभावबन्धाः रत्नोपलप्रकरसम्भव एष दूरात् रङ्गादिराजचरणावनितावतीनाः रत्नोपलप्रकरसम्भव एष दूरात् रङ्गाधिराजचरणावनितावकीनः रत्नोपलप्रकरसम्भव एष दूरात् रङ्गाधिराजचरणावनितावकीनः आर्द्रापराधपरिच्छिन्नधियां प्रजानान्
आश्वासनार्थ इव भाति करप्रसारः आर्द्रापराधपरिखिन्न धियां प्रजानाम् आश्वासनार्थ इव भाति करप्रसारः आर्द्रापराधपरिखिन्न धियां प्रजानाम् आश्वासनार्थ इव भाति करप्रसारः व्यामुह्यतो विषयिबालमृगान् मदीयान् संसारघर्मजनितासु मरीचिकासु व्यामुह्यतो विषयबालमृगान्मदीयान् संसारघर्मजनितासु मरीचिकासु व्यामुह्यतो विषयिबालमृगान् मदीयान् संसारघर्मजनितासु मरीचिकासु आदामनि प्रगुणरत्नमरीचिजालैः आकृष्य विष्टमय केशवकान्तिसिन्धौ पादावनि प्रगुणरत्नमरीचिजालैः आकृष्य विश्रमय केशवकान्तिसिन्धौ पादावनि प्रगुणरत्नमरीचिजालैः आकृष्य विश्रमय केशवकान्तिसिन्धौ अन्तर्निधाय मुनिभिः परिरक्ष्यमाणाम् आत्मीयरश्मिगुणितां मणिपादरक्षे अन्तर्निधाय मुनिभिः परिरक्ष्यमाणाम् आत्मीयरश्मिगुणितां मणिपादरक्ष्ये अन्तर्निधाय मुनिभिः परिरक्ष्यमाणाम् आत्मीयरश्मिगुणितां मणिपादरक्षे रङ्गेशपादकमलप्रतिपन्नमुद्राम् नीवीमवैमि भवतीं निगमान्तवाचाम् रङ्गेशपादकमलप्रतिपन्नमुद्रा नीवीमि वैमि भवतीं निगमान्तवाचाम् रङ्गेशपादकमलप्रतिपन्नमुद्राम् नीवीमवैमि भवतीं निगमान्तवाचाम् नीवीम् अवैमि नीवीमिवैमि भवता नीवीमवैमि नीवीमवैमि भवतीं निगमान्तवाचाम् रामस्य रङ्गवसतेश्चरणानुषङ्गात् अष्टां गतां परमपावनतां दधाना रामस्य रङ्गवसतेश्वरणानुषङ्गात् काष्ठां गतां परमपावनतां दधान रामस्य रङ्गवसतेश्चरणानुषङ्गात् काष्ठां गतां परमपावनतां दधाना पदावनि प्रचुररत्नशिलानिबद्धा संसारसन्तरणसेतुरसि प्रजानाम् पादावनि प्रचुररत्नशिलानिबद्धा संसारसन्तरणसेतुरसि प्रजानाम् पादावनि प्रचुररत्नशिलानिबद्धा संसारसन्तरणसेतुरसि प्रजानाम् दिविषन्मकुटेषु सञ्चरन्त्याः प्रचुरस्ते मणिपादुके प्रकाशः दिविषन्मुकुटेषु सञ्चरन्त्याः प्रचुरस्ते मणिपादुके प्रकाशः दिविषन्मुकुटेषु सञ्चरन्त्याः प्रचुरस्ते मणिपादुके प्रकाशः दिविरङ्गपतेर्महोत्सवार्थम् वितता वन्दनमालिकेव भाति दिविरङ्गपतेर्महोत्सवार्थम् वितता वन्दनमालिकेव भाति दिविरङ्गपतेर्महोत्सवार्थम् वितता वन्दनमालिकेव भाति प्रभवन्ति ददीयसां स्वभावात् कवरत्नानि मुकुन्दपादरक्षे प्रभवन्ति दवीयसां स्वभावात् तव रत्नानि मुकुन्दपादरक्ष्ये प्रभवन्ति दवीयसां स्वभावात्
तव रत्नानि मुकुन्दपादरक्षे यसामिव हन्तलोहकान्ताः कठिनानां मनसां विकर्षणाय अयसामिव हन्तलोहकान्ताः कठिनानां मनसां विकर्षणाय अयसामिव हन्तलोहकान्ताः कठिनानां मनसां विकर्षणाय परिपश्यति देवि रङ्गनाथे रहसि त्वं सविधे निविश्य लक्ष्म्योः परिपश्यति देवि रङ्गनाथे रहसि त्वं सविधे निविश्य लक्ष्म्याः परिपश्यति देवि रङ्गनाथे रहसि त्वं सविधे निविश्य लक्ष्म्याः परिपुष्यसि रत्नदामभिस्वैः अनसूयेव मनोज्ञमङ्गरागम् परिपुष्यसि रत्नधामभिस्वैः अनसूयेव मनोज्ञमङ्गरागम् परिपुष्यसि रत्नदामभिस्वैः अनसूयेव मनोज्ञमङ्गरागम् स्वरत्नकरार्पितं नवीनं परिग्रह्य स्थिरमं सुखं मनोज्ञम् तव रत्नकरार्पितं नवीनम् परिगृह्य स्थिरमं सुखं मनोज्ञम् तव रत्नकरार्पितं नवीनं परिगृह्य स्थिरमं शुकं मनोज्ञम् जरदं सुखवत् सुखेन देहं कृतिनः केशवपादुके त्यजन्ति जरदं सुखवत् सुखेन देहम् रुधिनः केशवपादुके त्यजन्ति चरदं शुकवत् सुखेन देहं कृतिनः केशवपादुके त्यजन्ति अभितो मणिपादुके निबद्धैः कृतसंस्कारविशेषमात्मरत्नैः अभितो मणिपादुके निबद्धैः कृतसंस्कारविशेषमात्मरत्नैः अभितो मणिपादुके निबद्धैः कृतसंस्कारविशेषमात्मरत्नैः कुरुते भवती पदं मुरारेः कठिनेऽस्मिन् हृदि मे निवेशयोग्यम् कुरुते भवती पदं मुरारेः कठिनेऽस्मिन् हृदि मे निवेशयोग्यम् कुरुते भवती पदं मुरारेः कठिनेऽस्मिन् हृदि मे निवेशयोग्यम् निजरत्नकरञ्चलैर्मदीयान् अपराधानवधूय दत्तसाम्या निजरत्नकराञ्चलैर्मदीयान् अपराधान् अवधूय दत्तसाम्य निजरत्नकराञ्चलैर्मदीयान् अपराधानवधूय दत्तसाम्या मया सहितस्य रङ्गवर्तुः पदयोरर्पय पादुके स्वयं माम् रमया सहितस्य रङ्गभर्तुः पदयोरर्पय पादुके स्वयं माम् रमया सहितस्य रङ्गभर्तुः पदयोरर्पय पादुके स्वयं माम् रश्मिजालपरिवेशबन्धुरा रङ्गभूमिपतिरत्नपादुके रश्मिजालपरिवेशबन्धुरा रङ्गभूमिपतिरत्नपादुके रश्मिजालपरिवेशबन्धुरा रङ्गभूमिपतिरत्नपादुके विश्वलोचनविहङ्गहारिणी वागुरेव विददा विराजसे विश्वलोचनविहङ्गहारिणे वागुरेव वितता विराजसे रश्मि विश्वलोचनविहङ्गहारिणी वागुरेव वितता विराजसे मानसाम्बुजविकासहेतिभिः हेतुभिः सेवितामणिगणैः प्रभाकरैः मानसाम्भुजविकासहेतुभिः सेवितामणिगणैः प्रभाकरैः मानसाम्बुजविकासहेतुभिः सेविता मणिगणैः प्रभाकरैः
पादुके वहसि सद्भिराश्रितां देवि विष्णुपदसम्पदं नवाम् पादुके वहसि सद्भिराश्रिताम् देवि विष्णुपदसम्पदं नवाम् पादुके वहसि सद्भिराश्रितां देवि विष्णुपदसम्पदं नवाम् अधिशैतफणीश्वरस्य शौरेः स्वयमधिरूढपदोपधानपार्श्वा अधिशयितफणीश्वरस्य शौरेः स्वयमधिरूढपदोपधानपार्श्वा अतिशयितफणीश्वरस्य शौरेः स्वयमधिरूढपदोपधानपार्श्वा मणिवलयजुषाकरेण मन्दं स्पृशसि पदावनि पादयोर्युगं तत् मणिवलयजुषाकरेण मन्दम् स्पृशसि पदावनि पादयोर्युगं तत् मणिवलयजुषाकरेण मन्दं स्पृशसि पदावनिपादयोर्युगं तत् भवत्यन्ते त्वां प्रणतस्य जन्तोः तदोकोग्रज्वलनं त्वत्प्रकाशैः भवत्यन्ते त्वां प्रणतस्य जन्तोः तदोकोग्रज्वलनं त्वत्प्रकाशैः भवत्यन्ते त्वां प्रणतस्य जन्तोः तदोकोग्रज्वलनं त्वत्प्रकाशैः यतो नाड्या मध्यमया विनिर्यन् गतिं विन्दे केशवपादरक्षे यतो नाड्या मध्यमया विनिर्यन् गतिं विन्देत् केशवपादरक्ष्ये यतो नाड्या मध्यमया विनिर्यन् गतिं विन्देत् केशवपादरक्षे अशिथिलपरिणद्धा रश्मिजालैर्मणीनां दुरधिगमतमं नः पारमारोपयन्ति अशिथिलपरिणद्धा रश्मिजालैर्मणीनाम् दुरधिगतमतं नः पारमारोपयन्ति अशिथिलपरिणद्धा रश्मिजालैर्मणीनां दुरधिगमतमं नः पारमारोपयन्ति दुरधिगमतमं सूपर्लेटिव् दुरधिगमतमम् कर्णधारं दधाना भवसि भवपयोदेः पादुके पोतपत्री कमलनयनमाद्यं कर्णधारं दधाना भवसि भवपयोधे पादुके पोतपात्री कमलनयनमाद्यं कर्णधारं दधाना भवसि भवपयोधे पादुके पोतपात्री मणिकिरणगणैस्ते कल्पिते गुल्मभेदे मृगयुरिव कुरङ्गीं त्वां पुरस्कृत्य भव्याम् मणिकिरणगणैस्ते कल्पिते गुल्मभेदे मृगयुरिव कुरङ्गीं त्वां पुरस्कृत्य भव्याम् मणिगणकिरणैस्ते कल्पिते गुल्मभेदे मृगयुरिव कुरङ्गीं त्वां पुरस्कृत्य भव्याम् కొంచెం పిన్మున్న చదవంగా మణిగణ ఇల్లే మణికిరణగణైః मणिकिरणगणैः करेक्ट् मणिकिरणगणैस्ते कल्पिते गुल्मभेदे हरति चरणरक्षे भक्तिपाशावरुद्धं हृदय हरिणयूतं प्राणिनां रङ्गनाथः हरति चरणरक्षे भक्तिपाशावरुद्धम् हृदय हरिणयूथं पाणिनां रङ्गनाथः हरति चरणरक्षे भक्तिपाशावरुद्धं हृदय हरिणयूथं प्राणिनां रङ्गनाथः परिचितपदमूल पादुके रङ्गिनस्त्वं प्रभवति भुजमध्ये कौस्तुभोऽयं तथापि परिचितपदमूला पादुके रङ्गिणस्त्वम् प्रभवति भुजमध्ये कौस्तुभोऽयं तथापि परिचितपदमूला पादुके रङ्गिणस्त्वं
प्रभवति भुजमध्ये कौस्तुभोऽयं तथापि भवति वृषमधस्तात् तेजसा भव्यभुम्ना शलभितदुरितानां तावकानां मणीनाम् भवति वृषमधस्तात् तेजसा भव्यभूम्ना जलभितदुरितानां तावकानां मणीनाम् भवति वृषमधस्तात् तेजसा भव्यभूम्ना शलभितदुरितानां तावकानां मणीनाम् अल्पश्रेणीदिनपरिणतौ जन्तुजाले प्रसुप्ते विश्वव्याप्ते जगति तमसा पादुके तादृशेन कल्पश्रेणी दिनपरिणतौ जन्तुजाले प्रसुप्ते विश्वव्याप्ते जगति तमसा पादुके तादृशेन कल्पश्रेणी दिनपरिणतौ जन्तुजाले प्रसुप्ते विश्वव्याप्ते जगति तमसा पादुके तादृशेन स्त्यानालोकैस्तव मणिगणैर्वासगेह प्रदीपाः सम्पद्यन्ते सह कमलया जागरोकस्य यूनः स्त्यानालोकैस्तव मणिगणैर्वासगेह प्रदीपाः सम्पद्यन्ते सह कमलया जागरूकस्य यूनः स्त्यानालोकैस्तव मणिगणैर्वासगेह प्रदीपाः सम्पद्यन्ते सह कमलया जागरूकस्य यूनः श्रीरङ्गेन्दोश्चरणकमलद्वन्द्वसेवावलेपात् आरूढायां त्वयि मखभुजामानतान् मौलिभागान् श्रीरङ्गेन्द्रोश्चरणकमलद्वन्द्वसेवावलेपात् आरूढायां त्वयि मखभुजमातमानतान् मौलिभागान् श्रीरङ्गेन्दोश्चरणकमलद्वन्द्वसेवावलेपात् आरूढायां त्वयि मखभुजाम् आनतान् मौलिभागान् तेषां चूडामणिविरनगैस्तावकानां मणीनां केशा केशि प्रभवति मिथस्त्रास लेशोज्झितानाम् शेषां चूडामणिभिरनघैस्तावकानां मणीनाम् केशा केशि प्रभवति मिथस्त्रासलेशोज्झितानाम् तेषां चूडामणिभिरनघैस्तावकानां मणीनां केशाकेशि प्रभवति मिथस्त्रासलेशोज्झितानाम् त्वद्रत्नोपलरश्मिपञ्जरतनुत्राणं स्थिरं बिभ्रतः मातर्माधवपादुके न तु पुनर्हस्तैः स्पृशन्त्याकुलैः त्वद्रत्नोपलरश्मिपञ्जरतनुत्राणं स्थिरं बिभ्रतः मातर्माधवपादुकेन तु पुनर्हस्तैः स्पृशन्त्याकुलैः त्वद्रत्नोपलरश्मिपञ्जरतनुत्राणं स्थिरं बिभ्रतः मातर्माधवपादुकेन तु पुनर्हस्तैः स्पृशन्त्याकुलैः दुरोत्सिक्तदुराढ्यजिह्मगबिलद्वाः पालकोपानल ज्वालामित्रकठोरवेत्रलतिका दत्तार्धचन्द्रं वपुः दूरोत्सिक्तदुराज्यजिह्मगभिलद्वापालकोपानला ज्वालामित्रकठोरवेत्रलतिका दत्तार्धचन्द्रं वपुः दूरोत्सिक्तदुराढ्यजिह्मगबिलद्वाः पालकोपानल ज्वालामित्रकठोरवेत्रलतिका दत्तार्धचन्द्रं वपुः संवर्तोदितसूर्यकोटिसदृशीं रङ्गेशपादावनी प्रस्तौषीरतियत्नरत्ननिकरज्योतिश्छटामुद्भटाम् संवर्धोदितसूर्यकोटिसदृशीं रङ्गेशपादावनी प्रस्तौषी प्रतियत्नरत्ननिकरज्योतिष्ठटां बुद्घटाम्
संवर्तोदितसूर्यकोटिसदृशीं रङ्गेशपादावनि प्रस्तौषि प्रतियत्नरत्ननिकरज्योतिष्ठटाम् उद्भटाम् तन्मन्ये त्वदनन्यसूरिपरिषन्मध्ये निवेशायनः तादृग्वासरसेऽपि भेत्तुमचिरादस्माकमन्धं तमः तन्मन्ये त्वदनन्यसूरिपरिषन् मध्ये निवेशायनः त्वादृग्वासरसेऽपि भेत्तुमचिरात् अस्माकमन्धं तमः तन्मन्ये त्वदनन्यसूरिपरिषन्मध्ये निवेशायनः तादृग्वासरसेऽपि भेत्तुमचिरादस्माकमन्धं तमः सलीलं विन्यस्य त्वयि चरणरक्ते निजपदं यदृच्छानिष्क्रान्ते विहरति हरौ रङ्गरसिके सलीलं विन्यस्य त्वयि चरणरक्षे निजपदम् यदृच्छा निष्क्रान्ते विहरति हरौ रङ्गरसिके सलीलं विन्यस्य त्वयि चरणरक्षे निजपदं यदृच्छा निष्क्रान्ते विहरति हरौ रङ्गरसिके दिशासौधानष्टौ जनैषि तदा निर्भरमिलन् मणिच्छाया माया घनघटितकेतुं व्यतिकरान् दिशा सौधानस्तौ जनयसि तदा निर्भरमिलने मणिच्छाया माया घनघटितकेतु व्यतिकरान् दिशासौधानष्टौ जनेसि तदा निर्भरमिलन् मणिच्छाया माया घनघटितकेतुव्यतिकरान् महोर्घैराश्लिष्टमणिभिरवधूतद्युमणिभिः कथञ्चित् क्षेत्रज्ञैरधिगतपदाम् अम्ब भवति महार्घैराश्लिष्टां मणिभिरवधूतद्युमणिभिः कथञ्चित् क्षेत्रज्ञैरधिगतपदाम् अम्ब भवतीम् महार्घैराश्लिष्टां मणिभिरवधूतद्युमणिभिः कथञ्चित् क्षेत्रज्ञैरधिगतपदामम्ब भवतीम् मुकुन्देन त्रातुं पदकमलमूले विनिहितां निराबाधां मन्ये निधिमनघवाचां निरवधिम् मुकुन्देन त्रातुं पदकमलमूले विनिहिताम् निराबाधां मन्ये निधिमनघ वाचां निरवधीम् मुकुन्देन त्रातुं पदकमलमूले विनिहितां निराबाधां मन्ये निधिमनघवाचां निरवधिम् अपत्रयं निरुन्धे पचति कषायान् विशोषयति पङ्कं तेजस्थितयमिदं ते शङ्के रङ्गेन्द्रपादुके तेजः तापत्रयं निरुन्धे पचति कषायान् विशोषयति पङ्खम् तेजस्त्रितयमिदं ते रङ्खे रङ्गेन्द्रपादुके तेजः आपत्रयं निरुन्धे पचति कषायान् विशोषयति पङ्कं तेजस्थितयमिदन्ते शङ्के रङ्गेन्द्रपादुके तेजः श्रीरङ्गनाथ दिव्यमणिपदकाभ्यां नमः इति रत्नसामान्यपद्धति श्रीरङ्गनाथचरणारविन्दयो समर्पयामि अथ षोडश बहुरत्नपद्धति श्रीरङ्गनाथ दिव्यमणिपदकाभ्यां नमः मुखबाहुरुपादेभ्यो वर्णान् स्पृष्टवतः प्रभोः मुखबाहोरुपादेभ्यो वर्णान् सृष्टवतः प्रभोः मुखबाहुरुपादेभ्यो वर्णान् सृष्टवतः प्रभोः पद्ये पादुकाहं रत्नैः व्यक्तवर्णं व्यवस्थितम् प्रपद्ये पादुकां रत्नैः व्यक्तवर्णव्यवस्थितिम् प्रपद्ये पादुकां रत्नैर्व्यक्तवर्णव्यवस्थितिम् मणिभिः सितरक्तपीतकृष्णैः मणिभिः सितरक्तपीतकृष्णैः मणिभिः सितरक्तपीतकृष्णैः
भवती काञ्चन पादुके विचित्रा भवती काञ्चन पादुके विचित्रा भवती काञ्चन पादुके विचित्रा युगभेदविकल्पितं मुरारेः युगभेदविकल्पितं मुरारेः युगभेदविकल्पितं मुरारेः युगपद्दर्शयतीव वर्णभेदम् युगपद्धर्शयतीव वर्णभेदम् युग युगपद्दर्शयतीव वर्णभेदम् नवरत्नविचित्रिता मुरारेः नवरत्नविचित्रिता मुरारेः नवरत्नविचित्रिता मुरारेः हरयोस्त्वं मणिपादुके विभासि पदयोस्त्वं मणिपादुके विभासि पदयोस्त्वं मणिपादुके विभासि वखण्डवती वसुन्धरेव नवखण्डवती वसुन्धरेव नवखण्डवती वसुन्धरेव प्रणयाज्जन्मपदं समाश्रयन्ती प्रणयाज्जन्मपदं समाश्रयन्ति भुवं प्रणयाज्जन्मपदं समाश्रयन्ती ಪ್ರಣಯಾತ್ ಜನ್ಮ ಭುವಂ ಇದೆ ಪ್ರಣಯಾತ್ ಜನ್ಮ ಪದಂ ಅಂತ ಮಾಡ್ಕೋಬೇಕು. ಹೌದು, ಜನ್ಮಪದ ಮಾಡ್ಕೊಳ್ಳಿ. सहसा विनिवेद्य सापराधाने सहसा विनिवेद्य सापराधान् सहसा विनिवेद्य सापराधान् तदधीनः स्वपदे मुकुन्दपादे त्वदधीनः स्वपदे मुकुन्दपादे त्वदधीनः स्वपदे मुकुन्दपादे ऋणोपलसक्तमौक्तिकश्रीः अरुणोबलसक्तमौक्तिकश्रीः अरुणोपलसक्तमौक्तिकश्रीः स्मयमानेव विभासि पादुके त्वम् स्वयमानेव विभासि पादुके त्वम् स्मयमानेव विभासि पादुके त्वम् बहुरत्नसमुद्भवं मयूखम् बहुरत्नसमुद्भवं मयूखम् बहुरत्नसमुद्भवं मयूखम् तव मन्ये मणिपादुके मुरारेः तव मन्ये मणिपादुके मुरारेः तव मन्ये मणिपादुके मुरारेः चरणोपगतं मयूरपिञ्छम् चरणोपगतं मयूरपिञ्छम् चरणोपगतं मयूरपिञ्छम् मकुटारोहणसाहसं प्रमाष्टुम् मुकुटारोहणसाहसं प्रमार्ष्टुम् मकुटारोहणसाहसं प्रमाष्टुम् कृपया हरिनीलमौक्तिकानाम् प्रभया हरिनीलमौक्तिकानाम् प्रभया हरिनीलमौक्तिकानाम् विकसन्त्या विद्दिशसीव पादुके त्वम् विकसन्त्यादिशसीव पादुके त्वम् विकसन्त्यादिशसीव पादुके त्वम् मधुभिच्चरणहरविन्दलक्ष्म्याः मधुभिच्चरणारविन्दलक्ष्म्याः मधुभिच्चरणारविन्दलक्ष्म्याः रजमिन्दीवरपुण्डरीकबद्धाम् सजमिन्दीवरपुण्डरीकबद्धाम् स्वजमिन्दीवरपुण्डरीकबद्धाम् तव माधव पादुके मणीनाम् तव माधव पादुके मणीनाम् तव माधव पादुके मणीनाम् कृपया देवि सितासितारुणानाम् प्रभया देवि सितासितारुणानाम् प्रभया देवि सितारुणानाम् वहते गिरिशस्य मौलिगङ्गा वहते गिरिशस्य मौलिगङ्गा वहते गिरिशस्य मौलिगङ्गा कुमुदेन्दीवरपद्मकाननानि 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 पृथग्विधानाम् द्युतिभिर्मणीनाम् पृथग्विधानाम् द्युतिभिर्मणीनाम्
पृथग्विधानां द्युतिभिर्मणीनां त्वां पादुके लोहितशुक्लकृष्णाम् त्वां पादुके लोहितशुक्लकृष्णाम् त्वां पादुके लोहितशुक्लकृष्णां विहारहेतोरिहरङ्गभर्तुः विहारहेतोरिहरङ्गभर्तुः विहारहेतोरिवरङ्गभर्तुः पदानुशक्तां प्रगतिं प्रतीमः पादानुशक्तां प्रकृतिं प्रतीमः पादानुशक्तां प्रकृतिं प्रतीमः कमालनीलद्युतिमिन्द्रनीलैः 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 मुक्तानुविद्धां मणिपादुके त्वाम् मुक्तानुविद्धां मणिपादुके त्वाम् मुक्तानुविद्धां मणिपादुके त्वाम् अवैमिरङ्गेश्वरकान्तिसिन्धोः अवैमि रङ्गेश्वरकान्तिसिन्धोः अवैमि रङ्गेश्वरकान्तिसिन्धोः विलामविश्रान्तगतागतार्हाम् वेलामविश्रान्तगतागतार्हाम् वेलामविश्रान्तगतागतार्हाम् अवैमिरङ्गेश्वरपादुकाभ्याम् अवैमि रङ्गेश्वरपादुकाभ्याम् अवैमि रङ्गेश्वरपादुकाभ्याम् अकालकाल्यं विभवं विधातुम् अकालकाल्यं विभवं विधातुम् अकालकाल्यं विभवं विधातुम् वज्रेन्द्रनीलं व्यपदेशदृश्यम् वज्रेन्द्रनीलव्यपदेशदृश्यम् वज्रेन्द्रनीलव्यपदेशदृश्यम् वन्दीकृतं नो नमः स्त्रियामम् वन्दीकृतं नो नमः स्त्रियामम् बन्दीकृतं नो नमः स्त्रियामम् पदस्य गोप्त्री भवति मुरारेः पदस्य गोप्त्री भवति मुरारेः पदस्य गोप्त्री भवति मुरारेः भवति मुरारे मणिस्पृशा मौक्तिकरत्नभासा मणिस्पृशा मौक्तिकरत्नभासा मणिस्पृशा मौक्तिकरत्नभासा अन्तर्दृशं साञ्जनया मुनीनाम् अन्तर्दृशं साञ्जनया मुनीनाम् अन्तर्दृशं साञ्जनया मुनीनाम् अनक्तिकर्पूरशलाकयेव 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 अनक्ति ಅಂತಿದೆ ಅನಕ್ತಿ ಮಾಡ್ಕೋಬೇಕು अनक्तिने सरि मुक्तामयूकः प्रकरैस्तुभद्रा मुक्तामयोघप्रकरैः सुभद्रा मुक्तामयूखप्रकरैः सुभद्रा कृष्णा महेन्द्रोपलरश्मिजालैः कृष्णा महेन्द्रोपलरश्मिजालैः कृष्णा महेन्द्रोपलरश्मिजालैः मान्या मुरारेर्मणिपादुके त्वम् मान्या मुरारेर्मणिपादुके त्वम् मान्या मुरारेर्मणिपादुके त्वम् विहारयुक्ता विजयं वृणोषि विहारयुक्ता विजयं वृणोषि विहारयुक्ता विजयं वृणोषि विचित्रवर्णां मणिपादुके त्वाम् विचित्रवर्णां मणिपादुके त्वाम् विचित्रवर्णां मणिपादुके त्वाम् छन्दोमयीं सामनिबद्धगीतिम् छन्दोमयीं सामनिबद्धगीतिम् छन्दोमयीं सामनिबद्धगीतिम् मुनीन्द्रजुष्टां द्विपदां मुरारेः मुनीन्द्रजुष्टां द्विपदां मुरारेः मुनीन्द्रजुष्टां द्विपदां मुरारेः प्रत्यायिकां काञ्चिदृचं प्रतीमः
प्रत्यायिकां काञ्चिदृचं प्रतीमः प्रत्यायिकां काञ्चिदृचं प्रतीमः प्रसेदुषी गोत्रविदः प्रणामैः प्रसेदुषी गोत्रभिधः प्रणामैः प्रसेदुषी गोत्रभिदः प्रणामैः स्नासि रङ्गेश्वर पादुके त्वम् पुष्णासि रङ्गेश्वर पादुके त्वम् उष्णासि रङ्गेश्वर पादुके त्वम् प्रभासंवलनापदेशात् मणिप्रभा संवलनापदेशात् मणिप्रभा संवलनापदेशात् प्रायस्तदर्हाणि शरासनानि रायस्तदर्हाणि शरासनानि प्रायस्तदर्हाणि शरासनानि शोणाश्मनां तव हरिन्मणिरश्मिभिन्नम् शोणाश्मनां तव हरिन्मणिरश्मिभिन्नम् शोणाश्मनां तव हरिन्मणिरश्मिभिन्नम् बालातपं बलिविमर्दनपादरक्षे बालातपं बलिविमर्दनपादरक्ष्ये बालातपं बलिविमर्दनपादरक्षे श्यामीकृतं सुखशकुन्तगणप्रवेशात् श्यामीकृतं शुकशकुन्तगणप्रवेशात् श्यामीकृतं शुकशकुन्तगणप्रवेशात् शङ्खे सतां किमपि शालिवनं विपक्वम् शङ्खे सतां किमपि शालिवनं विपक्वम् शङ्के सतां किमपि शालिवनं विपक्वम् सम्भिद्यमानमणिविद्रुममौक्तिकश्रीः संविद्यमानमणिविद्रुममौक्तिकश्रीः सम्भिद्यमानमणिविद्रुममौक्तिकश्रीः सैरन्ध्रिकेव भवती मणिपादरक्षे वैरन्द्रिकेव भवति मणिपादरक्ष्ये सैरन्ध्रिकेव भवती मणिपादरक्षे प्रस्तौति रङ्गनृपतेश्चरणारविन्दे प्रस्तौतिरङ्गनृपतेस्तरचरणारविन्दे प्रस्तौतिरङ्गनृपतेश्चरणारविन्दे कस्तूरिका घसृणचन्दनपङ्कचर्चा कस्तूरिका घसृणचन्दनपङ्कचर्चाम् कस्तूरिका घसृणचन्दनपङ्कचर्चाम् आतन्वतीमसुरमर्दनपादरक्षे आतन्वतीम् असुरमर्दनपादरक्ष्ये आतन्वतीमसुरमर्दनपादरक्षे शुद्धान्तपक्ष्मलदृशां मदनेन्द्रजालम् शुद्धान्तपक्मलदृशाम् मदनेन्द्रजालम् शुद्धान्तपक्ष्मलदृशां मदनेन्द्रजालम् वैहोरिकीं विविधरत्नमयूखलक्ष्म्यात् वैहारिकीम् विविधरत्नमयूखलक्ष्मात् लक्ष्यात् वैहारिकीं विविधरत्नमयूखलक्ष्यात् लक्ष्यान लक्षात् लक्ष्यात् ಇರ್ಕದಿತ್ಲ ನಿಮಿಷ ಅಸುರ ಮರ್ದನನಾದ ಶ್ರೀರಂಗನಾಥನ ಪಾದಕಿಯೇ ನೀನು ವಿವಿಧವಾದ ರತ್ನಗಳ ಕಾಂತಿಯ ನೆಪದಿಂದ ಅಂತಃಪುರ ಸ್ತ್ರೀಯರನ್ನು ಕುರಿತಂತೆ ಮನ್ಮಥನ ಇಂದ್ರಜಾಲವನ್ನು ಬೀಸುತ್ತಿರುವುದು ವಿಹಾರಕ್ಕಾಗಿ ಎಂಬುದಾದ ನವಿಲುಗರಿಯ ದೊಂದೆಯನ್ನು ತೋರುತ್ತಿರುವೆ ಲಕ್ಷ್ಯ ಎಂದು ಭಾವಿಸುತ್ತೇನೆ. ಸೊ ಲಕ್ಷ್ಮಿ ಅಲ್ಲ, ಅದು ಲಕ್ಷ್ಯನೇ ಸರಿ. ಲಕ್ಷಾತ್ ಲಕ್ಷ್ಯ ಕಾಕ ಶಾವತ್ತು ಯಾವತ್ತು ಇಲ್ಲ, ಯಾವತ್ತಿಲ್ಲ, ಬರೀ ಲಕ್ಷಾತ್. ಇಲ್ಲ ಲಕ್ಷ್ಯಾತೆ ಸರಿ. ಲಕ್ಷ್ಯ ಯಾವತ್ತು ಬೇಕು ಅಲ್ಲಿ, ಯಾವತ್ತು ಬೇಕು ಮಾಮ. ಯಾವತ್ತು ಸೇರಿಸ್ಕೋಬೇಕು, ಅಲ್ಲಿ ಬಿಟ್ಟೋಗಿದ್ದೇನಲ್ಲ. ಯಾವತ್ತು ಹಾಕೋಬೇಕಾ? ಹೌದು ಹೌದು. ಹೌದು. ಈಗ ಲಕ್ಷ್ಯ ಅಂದ್ರೆ ಏನು? ಗುರಿ ಅಂತ. ಗುರಿ. ಲಕ್ಷ್ಯಾತ್ ಮನ್ಯೆ ಸಮುದ್ವಹಸಿ ಮೋಹನ ಪಿಂಚಿಕಾ ತ್ವಂ. ಮನ್ಯೆ ಸಮುದ್ವಹಸಿ ಮೋಹನ ಪಿಂಚಿಕಾಂ ತ್ವಂ. ಮನ್ಯೆ ಸಮುದ್ವಹಸಿ ಮೋಹನ ಪಿಂಚಿಕಾಂ ತ್ವಂ.
रत्नैर्व्यवस्थितसितासितशोणवर्णैः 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 आलोकवद्भिरजहच्छ्रुतिसन्निकर्षैः आलोकवद्भिरजः सन्निकर्षैः आलोकवद्भिरजहच्छ्रुतिसन्निकर्षैः द्रष्टुं मुकुन्दचरणावनिमेषदृश्यौ द्रष्टुं मुकुन्दचरणावनिमेषदृश्यौ द्रष्टुं मुकुन्दचरणावनिमेषदृश्यौ चरणौ अनिमेषदृश्यौ संधि आದ್ರೆ चरणावनिमेष नृत्यौ दृश्यौ बರುತ್ತೆ संदृश्यसे जननि संभृतनेत्रपङ्क्तिः सन्दृश्यसे जननि संभृतनेत्रपङ्क्तिः सन्दृश्यसे जननि संभृतनेत्रपङ्क्तिः तारुत्मतान्तरितमौक्तिकपङ्क्तिलक्ष्यात् गारुत्मतान्तरितमौक्तिकपङ्क्तिलक्ष्यात् ಇಲ್ಲೂ ಯಾವತ್ತು ಹಾಕೋಬೇಕು ಹೌದು तारुत्मतान्तरितमौक्तिकपङ्क्तिलक्ष्यात् दूर्वा मधुकरचितं दुरितोपशान्त्यै दूर्वा मधुकरचितं दुरितोपशान्त्यै दूर्वा मधुकरचितं दुरितोपशान्त्यै मातः स्वयं वहसि मुग्धधियां प्रजानाम् मातः स्वयं वासि मुग्धधियां प्रजानाम् मातः स्वयं वासि मुग्धधियां प्रजानाम् मङ्गल्यमाल्यमिव माधव पादुके त्वम् मङ्गल्यमाल्यमिव माधव पादुके त्वम् मङ्गल्यमाल्यमिव माधव पादुके त्वम् गङ्गाधिराजपदरक्षिणि राजते ते रङ्गाधिराजपदरक्षिणि राजते ते रङ्गाधिराजपदरक्षिणि राजते ते वज्रोपसङ्घटितमौक्तिकविद्रुमश्रीः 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 सक्ताचिरं मनसि संयमिनां निवासात् सक्ताचिरं मनसि संयमिनां निवासात् सक्ताचिरं मनसि संयमिनां निवासात् सूर्येन्दुवह्निमयमण्डलवासनेव सूर्येन्दुवह्निमयमण्डलवासनेन सूर्येन्दुवह्निमयमण्डलवासनेव नेवान हौದು आसक्तवासवशिला शकलास्त्वदीयाः आसक्तवासवशिला शकला त्वदीयाः आसक्तवासवशिला शकलास्त्वदीयाः साक्तावतो शकलास्त्वदीयाः पद्मा सहाय पदरक्षिणि पद्मरागाः पद्मा सहाय पदरक्षिणि पद्मरागाः पद्मा सहाय पदरक्षिणि पद्मरागाः प्रत्यक्षयन्ति कमपि भ्रमराभिलीनम् प्रत्यक्षयन्ति कमपि भ्रमराभिलीनम् प्रत्यक्षयन्ति कमपि भ्रमराभिलीनम् पादारविन्दमकरन्दरसप्रवाहम् पादारविन्दमकरन्धरसप्रवाहम् पादारविन्दमकरन्दरसप्रवाहम् अन्तःपुराणि समयेष्वभिगन्तुमेका अन्तःपुराणि समयेष्वभिगन्तुमेका अन्तःपुराणि समयेष्वभिगन्तुमेका गङ्गेशितो ज्ञपयसीव पदावनि त्वम् रङ्गेशितो ज्ञपयसीव पदावनि त्वम् रङ्गेशितो ज्ञपयसीव पदावनि त्वम् मुक्तांशुजालमिलनादृचिरः प्रवालैः मुक्तांशुजालमिलनदृचिरैः प्रवालैः मुक्तांशुजालमिलनादृचिरैः प्रवालैः गङ्गाधरं स्मितविशेषयुतं प्रियाणाम्
బింబాధరం స్మితవిశేషయుతం ప్రియాణాం బింబాధరం స్మిత విశేషయుతం ప్రియాణాం రంగేశ్వరస్య మృగయోశ్చరణావసక్తాం రంగేశ్వరస్య మృగయోశ్చరణావసక్తాం రంగేశ్వరస్య మృగయోశ్చరణావసక్తాం రక్ష కపీంద్రమకుటేషు నివేశయోగ్యాం రక్షకపీంద్రమకుటేషు నివేశయోగ్యం రక్షః కపీంద్రమకుటేషు నివేశయోగ్యాం మన్యే పదావని నిబద్ధ విచిత్రరత్నాం మన్యే పదావని నిబద్ధ విచిత్రరత్నం మన్యే పదావని నిబద్ధ విచిత్రరత్నాం మాయా మృగస్య రచితామిమ చర్మణా త్వం మాయా మృగస్య రచితామివ చర్మణా త్వం మాయా మృగస్య రచితాం చరణామివ త్వం బద్ధోసి రంగపతి విభ్రమ పాదుకే త్వం బద్ధాసి రంగపతి విభ్రమ పాదుకే త్వం బధ్నాసి రంగపతి విభ్రమ పాదుకే త్వం మయా కిరాతమకుటేన వబర్హమాలాం మాయా కిరాతమకుటే నవబర్హమాలాం మాయా కిరాతమకుటే నవబర్హమాలాం ఆకృష్టమాసవధనుష్యకలైర్మణీనాం ఆకృష్టవాసవధనుశ్చకలైర్మణీనాం ఆకృష్టవాసవధనుష్యకలైర్మణీనాం అన్యోన్యసంఘటిత కర్బురితైర్మయూకైః అన్యోన్యసంఘటిత కర్భురితైర్మయూఖైః అన్యోన్యసంఘటిత కర్పూరితైర్మయూఖైః అన్యోన్యబంధురహరిన్మణిపద్మరాగా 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 రంగేశ్వరస్య చరణావనిరాజసే త్వం రంగేశ్వరస్య చరణావనిరాజసే త్వం రంగేశ్వరస్య చరణావనిరాజసే త్వం ఆత్మోపమాన విభవాచరితార్థయంతి ఆత్మోపమాన విభవా చరితార్థయంతి ఆత్మోపమాన విభవాచ్చరితార్థయంతి శైలాత్మజా గిరిశయోరివ మూర్తిమేకాం శైలాత్మజా గిరిశయోరివ మూర్తిమేకాం శైలాత్మజా గిరిశయోరివ మూర్తిమేకాం తాపత్రయ ప్రశమనాయ సమాశ్రితానాం తాపత్రయ ప్రశమనాయ సమాశ్రితానాం తాపత్రయ ప్రశమనాయ సమాశ్రితానాం సందర్శితారుణసితాసితరత్నపంక్తిః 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 పుష్ణోసి రంగనృపతేర్మణిపాదుకే త్వం పుష్ణాసిరంగనృపథే మణిపాదుకే త్వం పుష్ణాసిరంగనృపతేర్మణిపాదుకే త్వం కాయः సరోజకుముదోత్పలకాననాని రాయः సరోజకుముదోత్పలకాననాని ప్రాయः సరోజకుముదోత్పలకాననాని దేహద్యుతిం ప్రకటయంతి మహేంద్రనీలాः దేహద్యుతిం ప్రకటయంతి మహేంద్రనీలాః దేహద్యుతిం ప్రకటయంతి మహేంద్రనీలాః శౌర్యః పదాంబుజరుచిం తవ పద్మరాగాः శౌరే పదాంబుజరుచిం తవ పద్మరాగాః శౌరేః పదాంబుజరుచిం తవ పద్మరాగాః అన్యోన్యలబ్ధపరభాగతయా త్వమీశాం అన్యోన్యలబ్ధపరభాగతయా త్వమీశాం అన్యోన్యలబ్ధపరభాగతయా త్వమీశాం ఆభాతి కాంతిరపరామణిపాదరక్షే ఆభాతి కాంతిరపరామణిపాదరక్షే ఆభాతి కాంతిరపరా మణిపాదరక్షే ఆకీర్ణమౌక్తిక హరిన్మణిపద్మరాగాం
आकीर्णमौक्तिकहरिन्मणिपद्मरागाम् आकीर्णमौक्तिकहरिन्मणिपद्मरागाम् अम्भोजलोचन पदावनि त्वाम् अम्भोजलोचनपदावनि भावये त्वाम् अम्भोजलोचनपदावनि भावये त्वाम् तत्पादविष्टमजुषाम् श्रुतिसुन्दरीणाम् तत्पादविष्टमजुषाम् श्रुतिसुन्दरीणाम् त्वत्पादविश्रमजुषाम् श्रुतिसुन्दरीणाम् वर्णोपधानमिव मौलिनिवेशयोग्यम् वर्णोपधानमिव मौलिनिवेशयोग्यम् वर्णोपधानमिव मौलिनिवेशयोग्यम् असन्नवासवशिलाशकलाः त्वदीयाः वासन्नवासवशिला शकलः त्वदीयाः आसन्नवासवशिलाशकलास्त्वदीयाः मे क्षणस्य पदरक्षिणि पद्मरागाः पद्मे क्षणस्य पदरक्षिणि पद्मरागाः पद्मे क्षणस्य पदरक्षिणि पद्मरागाः सम्भावयन्ति समये क्वचिदुष्णभानोः सम्भावयन्ति समये क्वचिदुष्णभानोः सम्भावयन्ति समये क्वचिदुष्णभानोः सद्यः प्रसूतयमुना सुभगामवस्थाम् सद्यः प्रसूतयमुना सुभगामवस्थाम् सद्यः प्रसूतयमुना सुभगामवस्थाम् मुक्तेन्द्रनीलमणिभिर्विहिते भवत्याः मुक्तेन्द्रनीलमणिभिर्विहते भवत्याः मुक्तेन्द्रनीलमणिभिर्विहिते भवत्याः पङ्क्तिदृढे परमपूरुषपादरक्षे पङ्क्तिदृढे परमपूरुषपादरक्षे पङ्क्तिदृढे परमपूरुषपादरक्षे मन्ये समश्चितजनस्य तवानुभावात् मन्ये समाश्रितजनस्य तवानुभावात् मन्ये समाश्रितजनस्य तवानुभावात् उन्मोचिते सुकृतदुष्कृतशृङ्खले द्वे उन्मोचिते सुकृतदुष्कृतशृङ्खले द्वे उन्मोचिते सुकृतदुष्कृतशृङ्खले द्वे 560 ಶ್ಲೋಕಗಳಾಯಿತು. ಶ್ರೀರಂಗನಾಥ ದಿವ್ಯಮಣಿ ಪಾದುಕಾಭ್ಯಾಂ ನಮಃ. ಕವಿತಾರ್ಕಿಕ ಸಿಂಹಾಯ ಕಲ್ಯಾಣ ಗುಣಶಾಲಿನೇ ಶ್ರೀಮತೆ ವೆಂಕಟೇಶಾಯ ವೇದಾಂತ ಗುರವೇ ನಮಃ. ವಾದಿದ್ವ್ಯ ಶಿರೋಭಂಗ श्वेतां विषयतां भुवि ವದ್ಯರೇ ನಮ್ಮ ಇವ್ರು